साम्राट् अशोकः। यदा मौर्यचक्रवर्ती बिन्दुसारः अस्वस्थः आसीत् तदा तक्षशिलायां विद्रोहः आरब्धः। बिन्दुसारस्य ज्येष्ठपुत्रः सुषेणः तद्विषये अवधानं न दत्तवान्। अतः अशोकः स्वल्पेन सैन्येन सह तक्षशिलां गत्वा एकस्मिन् एव दिने विद्रोहं शमयित्वा प्रत्यागतवान्। राजधानीप्रवेशात् पूर्वमेव अशोकः मारणीयः इति सुषेणः उपायं कृतवान्, किन्तु सः उपायः विफलः अभवत्। तदनन्तरं नगरस्य सीमाप्रदेशे प्रवृत्तां दुर्घटनां निवेदितवन्तं प्रधानमन्त्रिणं भल्लाटकं राजा बिन्दुसारः उक्तवान्, कीदृशी दुर्घटना प्रवृत्ता? अशोकस्य कापि हानिः न अभवत् खलु? अशोकः कथं सैन्यं रचितवान्, कथं जयं प्राप्तवान् इति विस्तरेण भवान् मां वदति इति अहं निरीक्षमाणः आसम्। किन्तु एतादृशी दुर्वार्ता मया श्रोतव्या अभवत्, अपि च तस्याः दुर्वार्तायाः पृष्ठभूमिकाविषये चर्चनीयम् आपतितम् इति। मौनं श्रुतवन्तं प्रधानमन्त्रिणं राजा पुनश्च उक्तवान्, तक्षशिलायाः विद्रोहिणां प्रतिनिधयः केचन अत्र सन्ति इति भावयामि। तेषां विप्लवं शमितवतः अशोकस्य विषये प्रतीकारं कर्तुम् एतादृशं घोरं कार्यं ते कृतवन्तः इति मन्ये। भवान् किं वदति भल्लाटक इति। अवरोधभित्तितः सैन्यस्य उपरि महाशिलाः क्षिप्तवत्सु विद्रोहिषु केचन बद्धाः सन्ति। तेषां विचारणाम् अस्माकं नगररक्षकः कुर्वन् अस्ति। सद्यः सोऽपि अत्र आगच्छेत् इति उक्तवान् प्रधानमन्त्री। किन्तु अस्मिन् विचारे भवान् अन्यं कमपि शङ्कमानः अस्ति इति भासते इति वदन् कुतूहलेन राजा प्रधानमन्त्रिणं दृष्टवान्। आम् महाप्रभो, भवतः ऊहा युक्ता एव इति उक्तवान् प्रधानमन्त्री। प्रधानमन्त्रिणः उत्तरं श्रुत्वा महाराजः क्षणं यावत् दिग्भ्रान्तः अभवत्। नगररक्षकस्य विचारणया कीदृशी घोरा वार्ता प्रकाशिता भवेत् इति चिन्ताकुलोऽपि अभवत्। कञ्चित्कालं राजभवनं श्मशानमौनयुक्तम् अभवत्। कोऽपि सम्भाषणस्य अनुवर्तने आसक्तः न आसीत्। तावता नगररक्षकः तत्र आगत्य महाराजं मन्त्रिणं च नमस्कृतवान्। तस्य मुखं बहु गम्भीरम् आसीत्। भवतः विचारणा समाप्ता वा इति पृष्टवान् महाराजः। समाप्ता महाप्रभो इति मन्दस्वरेण उक्तवान् नगररक्षकः। कस्यापि राजद्रोहिणः हस्तक्षेपः अत्र न स्यात् खलु? एषा घटना आकस्मिकी स्यात् खलु इति पृष्टवान् महाराजः। न महाप्रभो, अवरोधभित्तेः शिलाः शिथिलीकृत्य तासाम् अधः काष्ठफलकानि योजितानि आसन्। पृष्ठतः स्थित्वा फलकानि यदा कम्पितानि तदा शिलाः सैन्यस्य उपरि पतिताः। तथा काष्ठफलकानां योजनं कष्टकरं कार्यमेव। तत्कार्यं कर्तुं न्यूनातिन्यूनं 100 जनाः अपेक्षिताः स्युः इति उक्तवान् नगररक्षकः। विश्वसितुमेव न शक्यते। अस्माकं दलपतिषु अन्यतमः आप्रातः तस्य उद्यानस्य समीपे एव आसीत् खलु? तथापि तावन्तः जनाः कार्यं कर्तुं कथं शक्ताः इति आश्चर्येण पृष्टवान् राजा। अस्माकं दलपतिषु अन्यतमः एव अस्मिन् विषये स्वमार्गदर्शनेन द्रोहिणः साहाय्यं कृतवान् अस्ति प्रभो इति उक्तवान् नगररक्षकः। कियत् औद्धत्यम्! इतः पूर्वम् एतादृशे राजद्रोहकार्ये मौर्यसैन्यस्य कोऽपि दलपतिः मनः न कृतवान् आसीत् इति आश्चर्येण उक्तवान् राजा।
मौर्यवंशस्य भाविना राज्ञा युवराजेन एव उत्कोचदानेन प्रलोभं जन्यते चेत् ततः प्रभावितः कश्चित् दलपतिः अत्र भागभाक् भवति चेत् किमाश्चर्यं महाराज इति उक्तवान् नगररक्षकः यातनायुक्तेन ध्वनिना। भवान् किं वदन् अस्ति इति पृष्टवान् महाराजः। महाप्रभो, क्षन्तव्यः अहम्। विचारणेन प्रकाशितस्य सत्यस्य निवेदनमेव मम धर्मः। मया उच्यमानं सर्वं यथार्थमेव इति विनयेन उक्तवान् नगररक्षकः। तदा किञ्चित्कालं यावत् तत्र मौनेन आवृतम्। मौनं भित्त्वा महाराजः उक्तवान्, अहं भवती पूर्णतया विश्वसिमि। भवान् मां सत्यवार्तां निवेदितवान् यत् तदर्थं भवन्तं भवतः राजभक्तिं च अहं हृत्पूर्वकम् अभिनन्दामि। आश्वस्तः खलु भवान् इति। एतं विषयं भवते निवेदयितुं ममापि बहु कष्टम् अभवत्। तथापि अहं कर्तव्यपालनार्थं हृदयं पाषाणीकृत्य आगतवान्। प्रभुना अहं क्षन्तव्यः इति उक्तवान् नगररक्षकः। तावत्पर्यन्तं मौनं शृण्वन् स्थितः प्रधानमन्त्री नगररक्षकम् उक्तवान्, भवता हृदयम् इतोपि कठोरं करणीयम् आपतितम् अस्ति। महाराजस्य राज्यहितस्य मौर्यवंशस्य गौरवस्य च रक्षणार्थम् अस्माभिः एतत् कुतन्त्रम् अप्रकाशितं यथा तिष्ठेत् तथा जागरूकता आश्रयणीया। अस्मिन् अपराधे ये भागभाजः सन्ति ते च एतत् रहस्योद्घाटनं यथा न कुर्युः तथा भवता व्यवस्था करणीया इति उक्त्वा महाराजं दृष्ट्वा मम सूचना प्रभोः सम्मता अस्ति इति भावयामि इति उक्तवान्। प्रधानमन्त्रिणः बुद्धिमत्तायां विवेकितायां च अहं विश्वसिमि इति उक्तवान् चिन्ताक्रान्तः महाराजः। ते तु आहत्य शताधिकाः सन्ति खलु इति स्वगतं वदन् इव मन्दस्वरेण प्रधानमन्त्रिणम् उक्तवान् नगररक्षकः। भवतु नाम, तथापि शाश्वतरूपेण तेषां मुखानि पिधातव्यानि एव। तत्कार्यमपि सूर्योदयात् पूर्वमेव भवेत्। प्रभाते सेनायाः उपरि शिलाः पातयित्वा युवराजम् अशोकं मारयितुं तक्षशिलायाः विद्रोहिणः एव प्रयत्नं कृतवन्तः आसन्। ते सर्वे बद्धाः, अपि च तेभ्यः मरणदण्डः अपि दत्तः इति वार्ता सडिण्डिमघोषं सर्वत्र प्रसारणीया इति सूचितवान् प्रधानमन्त्री। भवतः निर्णयः योग्यः एव, किन्तु इति अन्यत् किमपि वक्तुम् उद्युक्तः नगररक्षकः मध्ये एव स्थगितवान्। अस्माकं राज्यस्य राजवंशस्य च कीर्तेः संरक्षणार्थं भवान् शतं किं सहस्रजनान् मारयितुमपि न बिभेति किल इति पृष्टवान् प्रधानमन्त्री। किञ्चिदपि न बिभेमि इति उक्तवान् नगररक्षकः। अशोकस्य विषये युवराजस्य सुषेणस्य द्वेषः वैरं च अस्ति इति किंवदन्ती अपि राज्यस्य विभागस्य कारणं भवेत् कदाचित्। इदानीं बद्धान् यदि विमोचयामः तर्हि ते किंवदन्तीं प्रसारयन्ति खलु इति उक्तवान् प्रधानमन्त्री। आम्, भवता उक्तं सत्यमेव इति दृढस्वरेण उक्तवान् नगररक्षकः। साधु, साक्षात् अर्धरात्रसमये भवान् स्वस्य कर्तव्यं निर्दाक्षिण्यं निर्वर्तयतु इति आज्ञापितवान् महाराजः। नगररक्षकः महाराजं मन्त्रिणं च नमस्कृत्य ततः निर्गतवान्। नगररक्षकः यावत् राजभवनात् निर्गच्छन् आसीत् तावता अभिमुखम् आगतः सुषेणः तं पृष्टवान्, अहं श्रुतवान् यत् अशोकस्य हननस्य कुतन्त्रे बद्धः दलपतिः ममापि सहभागः अस्ति इति वदन् अस्ति इति। किम् एतत् सत्यम् इति। आम्, सः तथैव वदन् अस्ति इति उक्तवान् नगररक्षकः। असत्यं, सर्वम् असत्यम्।
असत्यं कथयतः तस्य मरणदण्डः विधातव्यः इति क्रोधेन उक्तवान् सुषेणः। तस्य वचनेन नगररक्षकः क्षणं यावत् दिग्भ्रान्तः। एतादृशः कुटिलबुद्धिः एव अस्माकं राजा भविष्यति खलु इति चिन्तयन् सः खेदं प्राप्तवान् अपि। दलपतिना उक्तम् असत्यं महाराजः जानाति किम् इति पुनः पृष्टवान् सुषेणः। महाराजाय दलपतिना उक्तस्य विषयस्य निवेदनं मम कर्तव्यं खलु युवराज इति उक्तवान् नगररक्षकः। अस्य वचने महाराजः विश्वसितवान् वा इति पृष्टवान् सुषेणः। तं विषयम् अहं वक्तुं न शक्नोमि युवराज इति उक्तवान् नगररक्षकः। तं विषयं श्रुत्वा महाराजः किं चिन्तितवान् इति पृष्टवान् सुषेणः। तत् वक्तुं कष्टमेव, किन्तु एकं विषयं तु जानामि यत् दलपतिना सह अस्मिन् कुतन्त्रे ये भागं गृहीतवन्तः तेभ्यः सर्वेभ्यः मरणदण्डः देयः इति महाराजः निर्णीतवान् अस्ति इति उक्तवान् नगररक्षकः। साधु साधु, योग्यः एव निर्णयः। अहम् इव मम पिता अपि महाबुद्धिमान् एव इति उक्त्वा सन्तोषेण करताडनं कृतवान् सुषेणः। नगररक्षकस्य असहनीयः कोपः आगतः, तथापि सः उद्गतं कोपम् अप्रदर्शयन् सत्यमेव युवराज इति उक्तवान्। तस्मिन् एव समये मगधस्य सेनाधिपतिः महाराजदर्शनाय तत्र आगतः। सः सुषेणं नमस्कृतवान्। नगररक्षकः अपि सेनाधिपतिं नमस्कृत्य अहमपि भवतः दर्शनाय एव इतः प्रस्थितवान् आसम् इति उक्तवान्। अत्रैव तिष्ठतु, अधुनैव आगमिष्यामि इति वदन् सेनाधिपतिः अग्रे गतवान्। भवन्तं मां च महाराजः एकदा एव आगन्तुम् उक्तवान् इति भाति इति वदन् सुषेणः अपि सेनाधिपतिना सह शीघ्रं गतवान्। महाराजः तौ दृष्ट्वा प्रमुखाणां भवतां त्रयाणाम् अपि अत्र युगपत् उपस्थितिः मम सौभाग्याय एव अभवत्। भवतां पुरतः कश्चन प्रमुखः विषयः वक्तव्यः अस्ति, उपविश्यताम् इति उक्तवान्। प्रधानमन्त्री, सेनाधिपतिः, सुषेणः च कौशेयतल्पयुक्ते पीठे उपविष्टवन्तः। किञ्चित् कालात्मकस्य मौनस्य पश्चात् महाराजः सुषेणं पश्यन्, सुषेण, मया यत् श्रुतं तस्मिन् विश्वसितुं मम मनः न अङ्गीकरोति भोः इति उक्तवान् चिन्ताकुलः सन्। भवता किं श्रुतम् इति अहं न जानामि खलु इति उक्तवान् सुषेणः। अहं किं श्रुतवान् इति भवान् सम्यक् जानाति एव। गच्छता कालेन सर्वमपि स्वयं प्रकाशितं भविष्यति, अपि च यत् यद् भवेत् तत् सर्वं कालः एव निर्णेष्यति। अतः अलम् अप्रस्तुतेन चिन्तनेन प्रकृतम् अनुसराम तावत्। अस्माकम् अधीनराज्येषु मुख्यायाः अवन्त्याः राजधानीम् उज्जयिनीं प्रति कश्चित् युवराजः राजप्रतिनिधित्वेन प्रेषणीयः इति प्रधानमन्त्रिणः सेनाधिपतेः च अभिप्रायः। भवन्तम् अशोकं च विहाय अन्यः एतत् कार्यार्थम् अर्हः कोऽपि नास्ति। अतः भवतोः अन्यतरेण तत्र गन्तव्यमस्ति। अन्यदपि अत्र किञ्चित् चिन्तनीयम् अस्ति। यावत् भवन्तौ भ्रातरौ द्वेषं परित्यज्य सामञ्जस्येन न भवतः, तावत् भवद्भ्यां परस्परं दूरे एव भवितव्यमिति वयं चिन्तयामः इति उक्तवान्। सुषेणः किमपि अवदन् मौनम् आश्रितवान्। भवान् उज्जयिनीं गमिष्यति वा इति पृष्टवान् महाराजः। अहम् अत्रैव भवामि इति उक्तवान् सुषेणः। भवान् ज्येष्ठः कुमारः इत्यतः भवते एव प्रथमं चयनस्य अवकाशं दत्तवान् अहम् अन्यत्र गमनार्थम्। भवान् न इच्छति इति कारणेन अशोकमेव प्रेषयिष्यामि। सः मम अभिप्रायम् अनुमन्यते इति अस्ति मम विश्वासः। भवतु, अधुना भवान् गन्तुम् अर्हति
इति उक्तवान् महाराजः। सुषेणः गमनार्थम् उत्थितवान्। महाराजः मां युवराजम् अभावयन् ज्येष्ठपुत्रः इति परिगणय्य व्यवहृतवान् इति तस्य कोपः आगतः। तथापि सः तम् अप्रकटयन् मन्दं बहिः प्रस्थितवान्। स्वस्य कार्यस्य अनुष्ठाने निरतः नगररक्षकः त्वरितमेव बद्धैः शतेन सैनिकैः सह दलपतिम् अपि वधास्थानं नीतवान्। तदा बद्धः दलपतिः नगररक्षकं दीनः सन् याचितवान्, स्वामिन्, कृपया मयि दयां प्रदर्शयतु। केवलम् एकवारं युवराजेन सुषेणेन मेलितुम् अवकाशं कल्पयतु। अहं कमपि दोषं न कृतवान्। सः यथा उक्तवान् तथा सर्वं कृतवान् अस्मि। तद्विना अधिकं किमपि अहं न जानामि इति। दलपतेः विलपनं श्रोतुम् अशक्तः नगररक्षकः भवते मरणदण्डः दातव्यः इति युवराजेन सुषेणेन एव उक्तम् अस्ति। जीवनस्य अन्तिमक्षणे विद्यमानस्य भवतः पुरतः असत्यकथनेन मम को वा लाभः इति उक्तवान्। किं युवराजः सुषेणः एव तथा उक्तवान् इति वदन् उच्चैः रोदनम् आरब्धवान् दलपतिः। आम्, यतः भवान् अस्मिन् कुतन्त्रे तमपि भागभाजम् उक्तवान् अस्ति, अतः भवता उक्तं सर्वम् असत्यमिति सः वदति इति उक्तवान् नगररक्षकः। हे भगवन्, कीदृशम् अन्याय्यं प्रवृत्तम्। मुग्धं मां वज्राङ्गुलीयकेन प्रलोभ्य भवतः भविष्यम् उज्ज्वलं करिष्यामि इति वचनं दत्त्वा अधुना एवम् उक्तवान् वा सः? एवं तर्हि अद्य मम या गतिः जाता सा एव गतिः तस्यापि भविष्यति इति वदन् वधस्थाने विलपनं कृतवान्। अल्पे एव काले तस्य शिरच्छेदः जातः। अनुवर्तते।